भौगोलिक आधारेण कविसमयानुशीलनम् इति विषयम् अधिकृत्य आयोज्यमानायां पञ्चदिनव्यापिन्यां राष्ट्रीयकार्यशालायां 12 सत्रे सम्प्रति वयं समवेताः स्मः। सत्रे अस्मिन् छात्रान् भवतः उद्बोधयितुं समागताः वर्तन्ते डॉक्टर कुम्पिल्लि विनयकुमारवर्याः श्रीमद् शंकर भगवत्पादानां सौन्दर्यलहरी शिवानन्दलहर्योः कविसमय विचारः इति विषयम् अधिकृत्य ये ते सम्प्रति व्याख्यानं कुर्वन्ति तान् अहं सम्प्रार्थये छात्रान् सुमधुरया रीत्या सुस्पष्टया रीत्या च उद्बोधयन्तु इति। हंसः पद्मवनं समिच्छति यथा नीलाम्बुदं चातकः कोकः कोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तथा चेतो वाञ्छति मामकं पशुपते चिन्मार्गमुग्यं विभो गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम्। हंसः पद्मवनं समिच्छति यथा नीलाम्बुदं चातकः कोकः कोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तथा चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम्। इत्ययं श्लोकः शंकर भगवत्पादैः विरचितायां शिवानन्दलहर्यां वर्तते। भवद्भिः दिनद्वयात् उपमानपदानि कानि उपमेयपदानि कानि उपमानोपमेययोः मध्ये कीदृशः सम्बन्धः भवति तेषु सर्वेषु अलङ्कारेषु कविसमयः कीदृशः भवति इत्येतादृशान् विषयान् भवन्तः जानन्तः एव वर्तन्ते। अस्मिन् श्लोके अधुना यं श्लोकं पठितवान् अहम् अस्मिन् श्लोके शंकर भगवत्पादाः कविसमयान् सर्वान् अपि अत्र आनीतवन्तः। अधुना एवं पृच्छामि आदौ हंसः इति पदमस्ति। हंसः इति उपमानं वा उपमेयं वा दत्तात्रेय? हंसः इति पदम् उपमानं वा उपमेयं वा? रवीन्द्र, हंसः इति पदम् उपमानं। हंसः उपमानं। हंसः सर्वदा पद्मानि इच्छति। किमर्थं? पद्मानाम् अधोभागे स्थितं काण्डं खादति हंसः। हंसः पद्मवनं समिच्छति यथा नीलाम्बुदं चातकः। चातकः चातकपक्षी कमिच्छति नीलाम्बुदं। भवद्भिः यस्मिन् दिने अत्र अभ्यासः कृतः वर्तते। अंबु ददाति इति अंबुदः। अंबुदं नाम मेघं। चातकः कीदृशं मेघम् इच्छति? जलसहितं मेघम् इच्छति। वर्षर्तौ स्थितं मेघम् इच्छति, न तु शरदृतौ ग्रीष्मर्तौ। सम्प्रति कः ऋतुः प्रचलति? विधात्री शिशिरर्तुः। अस्मिन् शिशिरर्थौ मेघाः जलसहिताः नैव भवन्ति। अत्र तदनन्तरं कोकः कोकनदप्रियं
కోకః కోకనద ప్రియం ఇచ్ఛతి చక్రవాక పక్షి ఇత్యర్థః. చంద్రం చకోరస్థతా చకోర పక్షి చంద్రమిచ్చతి. ఏతే పక్షిణः భవద్భిः श्रुताः खलु प्रतिदिनं. चकोरः चन्द्रस्य ज्योत्स्नां पिबति. भवद्भिः दृष्टो वा चकोरः? चन्द्रं चकोरस्तथा इत्येतावत् अत्र पूर्वार्धे कविसमयः एव वर्तते. श्रुति चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम्. अस्य श्लोकस्य भावः अयं वर्तते. हे गौरीश, हंसः यथा पद्मानि इच्छति, चातकपक्षी यथा वर्षाकालमेघमिच्छति, चक्रवाकपक्षी यथा सूर्यमिच्छति, चंद्रम नेच्छति. सूर्यं किमर्थम् इच्छति? रात्रौ द्रष्टुं न शक्नोति चक्रवाकः. प्रिया वियोगं न सहते चक्रवाकपक्षी, अतः सर्वदा सूर्यमेव इच्छति. दिवाकाले द्रष्टुं शक्नोति, रात्रौ द्रष्टुं न शक्नोति, अतः पार्श्वे प्रियां द्रष्टुम् इच्छति. एवमेव चकोरः चन्द्रमिच्छति. तद्वदेव भवतः पादपद्मयोः एव सर्वदा मम मनः यथा भवेत् तथा अनुगृह्णातु. अतः मम मनः चेतो वाञ्छति मामकं पशे. गौरीश, मम मनः वाञ्छति. कुत्र वाञ्छति? भवतः पादपद्मे. सर्वदा भवतः पादपद्मयोः एव मम मनः भवेदिति मम इच्छा वर्तते इति शङ्करभगवत्पादाः एव वर्णयति. अत्रापि गौरीनाथ भवत्पदाब्जयुगलम्, गौरीनाथ भवत्पदाब्जयुगलम्. अत्र भवत्पदाब्जयुगलम्, पदाब्ज अयं कविसमयः प्रसिद्धः. पादारविन्दे पदाब्जे प्रतिदिनं भवन्तः एतानि पदानि शृण्वन्तः एव वर्तन्ते. एवम् अत्र मङ्गलाचरणे एवं कविसमयः अस्ति इति मत्वा अहम् एवम् अत्र किञ्चित् मङ्गलाचरणविषये कथितवान्. सम्प्रति अधुना दिनद्वयादारभ्य रंगनाथन वर्यैः, सोमनाथदासवर्यैः, सूर्य हेब्बार महोदयेन च ये विषयाः उक्ताः तान् त्यक्त्वा एव अन्यान् विषयान् कथयामि. यदि यः कोऽपि विषयः मध्ये यदि तादृशः आगच्छति चेत् भवन्तः सूचयन्तु. तत् त्यक्त्वा अन्यं विषयं वयं जानीमः. अत्र भवद्भिः तावत् कविसमयः अस्यां कार्यशालायामेव श्रूयमानः वर्तते. पूर्वम् एतादृशः कविसमयः कक्षायां न श्रुतः खलु. अधुना भरतमुनिः कति रसान् अङ्गीकृतवान्, मम्मटमते कति वृत्तयः इत्येतादृशाः विचाराः ज्ञाताः. कविसमयाः कति, कः आलङ्कारिकः कस्मिन् ग्रन्थे कति कथितवान् इति तावत् कुत्रापि तथा न लभ्यते. परन्तु संक्षेपेण किञ्चित् अत्र कथयामि. ये विषयाः नोक्ताः तान् अत्र अलङ्कारशास्त्रे भरतमुनेः आरभ्य जगन्नाथपर्यन्तं प्रचलिते साहित्यविमर्शे कविसमयचर्चायाः तिस्रः दशाः भवितुम् अर्हन्ति. तिस्रः दशाः नाम काः वर्तन्ते इत्युक्ते अधुना पश्यामः. प्रथमदशा पुराणादिषु भामहोद्भटरुद्रट वामनादिग्रन्थेषु या कविसमयचर्चा दृश्यते सा
प्रथमा दशा इत्युक्ते अधुना दशात्रयं वर्तते। अत्र पुराणे अग्निपुराणे भगवान् व्यासः अनेकस्य तथाकेन बहूनां बहुभिः शुभः कवीनां समुदाचारः समयो नाम गीयते इति भगवान् व्यासः कथितवान्। इत्युक्ते अग्निपुराणे कविसमय विषयः व्यासऋषिना कथितः इति ज्ञायते। तदनन्तरं भामहोद्भटादयः, वस्तुतः भवन्तः एवं जानन्तु, प्राचीनाः आलङ्कारिकाः नवीनाः आलङ्कारिकाः इति कश्चन विभागः वर्तते। प्राचीन आलङ्कारिकेषु के अन्तर्भवन्ति? भामहोद्भट रुद्रट वामन प्रभृतयः प्राचीनाः भवन्ति। यद्यपि ते कविसमयम् अधिकृत्य किमपि नोक्तवन्तः, किन्तु लोकशास्त्र विरुद्धार्थग्रथनं दोषः इति कथयामासु। अतः वामनाचार्यः स्वकाव्यालङ्कार सूत्रवृत्तौ सम्प्रति काव्यसमयं शब्दशुद्धिं च दर्शयितुं प्रायोगिकाख्यम् अधिकरणम् आरभते। तत्र कविसमयस्तावत् उच्यते इति कांश्चन संदिग्धपदप्रयोगान्, तदनन्तरं किमस्ति, छन्दसां सम्प्रदायप्रयोगान् काव्यसमयत्वेन निरूप्यन्ते इति तावदेव तैः लिखितं वर्तते वामनाचार्यैः। तदनन्तरं द्वितीयदशायां के अन्तर्भवन्ति? कविसमयस्वरूप स्वभावान् प्रोक्तवान् राजशेखरः काव्यमीमांसायाम्। अयं दशमशताब्दीयः वर्तते। स्वकाव्यमीमांसायां सोऽयं कवीनां समयः काव्ये सुप्त इव स्थितः स साम्प्रतमिहास्माभिः यथा बुद्धि प्रबोधितः। अयं श्लोकः इतः पूर्वं भवद्भिः श्रुतः एव। कविसमयाः शयानाः आसन्, तर्हि तेषां शयानानां कविसमयानाम् उत्थापनं कः कृतवान्? राजशेखरः कृतवान् काव्यमीमांसायाम् इति एवम् अत्र विषयः वर्तते। तदनन्तरं यद्यपि कविसमय लक्षणं ज्ञातम् अशास्त्रीयम् अलौकिकञ्च परम्परायातं यथार्थम् उपनिबध्नन्ति कवयः स कविसमयः इति अत्र अहं पुनः न कथयामि। एवम् अत्र द्वितीयदशा या वर्तते, द्वितीयदशायां केवलं राजशेखरः एव अन्तर्भवति। तदनन्तरं तृतीयदशा वर्तते। राजशेखरानन्तरं काश्चन आलङ्कारिकाः कविसमयान् अधिकृत्य कथयामासुः। प्रायः भवद्भिः तेषां नामानि अपि न श्रुतानि भवन्ति। अजितसेनः, हेमचन्द्रः, अमरचन्द्रः, हरिसिंहः, देवेश्वरः, विश्वनाथः, केशवमिश्रः इत्यादयः ये वर्तन्ते, एते तृतीयदशायाम् अन्तर्भवन्ति। तर्हि भवन्तः एवं कथयितुं शक्नुवन्ति, अस्माकम् आलङ्कारिकेषु अन्तिमः आलङ्कारिकः कः अस्ति? अन्तिमः नवीनेषु नवीनालङ्कारिकेषु कः अन्तिमः? पण्डितराज जगन्नाथः। रसगंगाधरे कविसमयाः चमत्कार साधनानि काव्यसौन्दर्यहेतवः इति तादृशाः कविसमयाः न भवन्ति चेत् दोषः एव इति पण्डितराज जगन्नाथः उक्तवान्। पुनः कविसमयान् न लक्षितवान्। कविसमयाः अवश्यं भवेयुः, कविसमयाः चमत्कार साधनानि इति पण्डितराज जगन्नाथः एवं कथितवान्। अत्र यद्यपि तेलुगु भाषायां
टङ्कनं कर्तुं समयः नासीत्, अतः साक्षात् एवमेव स्थापितवान्। अत्र कथयामि, सर्वस्मिन् पर्वते गजाः भवन्ति वा? अस्माकं शृङ्गगिरौ, शृङ्गगिरिः नाम पर्वतः, शृङ्गगिरौ गजाः अटन्ति वा? गजाः सन्ति वा? यद्यपि प्रतिपर्वतं गजाः न भवन्ति, गजाः सन्ति इति वर्णनं क्रियते चेत् सः कश्चन कविसमयः। नाम एकस्मिन् वा द्वयोर्वा अथवा त्रिचतुरेषु पर्वतेषु गजाः भवेयुः, परन्तु यत्र गजाः न भवन्ति तत्रापि गजानां वर्णनं क्रियते चेत् तत्र कश्चन कविसमयः। इतः पूर्वं हंसः पद्मवनं समिच्छति इति श्लोकम् अहं श्रावितवान्। तत्र चकोरपक्षिणः ज्योत्स्नां पिबन्ति इति कश्चन कविसमयः, चातकपक्षिणः मेघजलमेव पिबन्ति इति कश्चन कविसमयः, चम्पकपुष्पभ्रमरयोः मध्ये विरोधः यथा भवेत् तथा वर्णनं क्रियते चेत् सः कश्चन कविसमयः, प्रियङ्गवृक्षाः स्त्रीणां स्पर्शेन पुष्पिताः भवन्ति चेत्, पल्लविताः भवन्ति चेत् सः कश्चन कविसमयः, चन्दनवृक्षाः मलयपर्वते भवन्ति चेत् कश्चन सः कविसमयः। चन्दनवृक्षाः मलयपर्वते एव भवन्ति वा? अन्यत्र न भवन्ति वा? परन्तु कवयः आधिक्येन मलयपर्वते एव भवन्ति इति वर्णयन्ति इति। कोकिलाः केवलं वर्षर्तौ एव कूजन्ति वा? कोकिलाः शरदृतौ, ग्रीष्मर्तौ, शिशिरर्थौ न कूजन्ति किं? परन्तु कश्चित् कविः ग्रीष्मर्तौ कोकिलः कूजति इति वर्णयति चेत् तत्र औचित्यं न भवति, सः कविसमयः नास्ति। कोकिलाः वसन्तर्तौ कूजन्ति चेत् तत्र तथा वर्णनं भवति चेदेव सः कविसमयः। अपि च इतोपि अत्र कविसमयाः भवद्भिः केचन ज्ञाताः, एतादृश कविसमयाः न भवेयुः। ते के इति किञ्चित् जानीमः। वसन्तर्तौ मालतीलता पुष्पिता इति न वर्णनीया। मालतीलता वसन्तर्तौ न पुष्पिता न पल्लविता इति न वर्णनीयं। किमर्थम् इत्युक्ते अयं कविसमयः नास्ति। पुनः चन्दनवृक्षाणां फलपुष्पाणि सन्ति इति न वर्णनीयम्। अशोकवृक्षस्य फलानि सन्ति इति न वर्णनीयम्। यद्यपि अत्र आन्ध्रभाषायाम् अस्ति, अहं तावत् संस्कृते कथयन् अस्मि। कृष्णपक्षे ज्योत्स्ना अस्ति इति न वर्णनीया, शुक्लपक्षे अंधकारः वर्तते इति न वर्णनीयः। अपि च दिवाकाले नीलोत्पलानि न वर्णनीयानि। एवम् अत्र केचन विषयाः एवं वर्तन्ते। अपि च अनन्तरविषयः, हंसाः वर्षर्तौ कुत्र गच्छन्ति? हंसाः भवन्तः जानन्ति। राजहंसास्तु ते चञ्चु चरणैरोहितैः सिताः मलिनैर्मल्लिकाख्यास्ते धार्तराष्ट्रासितेतरैः इति अमरकोशः। हंसाः, राजहंसाः, मल्लिकाः, धार्तराष्ट्राः इति हंसेषु चतुर्विधाः हंसाः भवन्ति इति। अतः वर्षर्तौ मानससरोवरं प्रति एते गच्छन्ति। एतेषां
उत्पत्ति स्थानं हिमालय शिखर पृष्ठभागे स्थितं मानस सरोवरमेव। एते हंसाः शीताकाले कुत्र आगच्छन्ति? गंगा यमुना नदी तीरानि प्रति आगच्छन्ति। वर्षर्तौ तावत् एते हंसाः उत्तरदिशं प्रति गच्छन्ति इति पक्षिशास्त्रज्ञानाम् अभिप्रायः। एवं तदनन्तरं इतः पूर्वं श्लोके उक्तवान् एव चकोर पदस्य व्युत्पत्तिः चकते चंद्रकिरणेन तृप्यति इति चकोरः। चकतृप्तो इति धातुः। यद्यपि अयं विषयः ज्ञातपूर्वः अतः पुनः नोच्यते। सम्प्रति कानिचन उदाहरणानि दर्शयामि। सौन्दर्यलहर्यां विद्यमानानि उदाहरणानि पश्यामः। शङ्करभगवत्पादैः कथं कविसमयाः तत्र प्रयुक्ताः वर्तन्ते। सौन्दर्यलहरी ग्रन्थे पश्यामः। स्मितज्योत्स्नाजालां तव वदनचन्द्रस्य पिबतां चकोरानामासीदतिरसतया चञ्चुजडिमा अतस्ते शीतांशोरमृतलहरीराम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्जिकधिया। स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोरानामासीदतिरसतया चञ्चुजडिमा अतस्ते शीतांशोरमृतलहरी माम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्जिकधिया। भवन्तः प्रतिदिनम् अल्पाहारं भोजनं च कुर्वन्ति। प्रतिदिनम् एकेनैव पदार्थेन खादितुं शक्नुवन्ति वा? विविधाः पदार्थाः अपेक्षिताः। प्रतिदिनं स एव अल्पाहारः भवति चेत् रसना नेच्छति। तद्वदेव अत्र चकोरपक्षिणः प्रतिदिनं चन्द्रस्य ज्योत्स्नां पीत्वा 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 श्रान्ताः। वस्तुतः चन्द्रज्योत्स्नापेक्षया मातुः परमेश्वर्याः जगदम्बिकायाः पार्वत्याः मुखे या ज्योत्स्ना वर्तते तां ज्योत्स्नां पीत्वा पीत्वा तेषां बोर् जातम्। चकोरपक्षि प्रतिदिनं एनां ज्योत्स्नामेव पिबामो वा? तदनन्तरं किं कुर्वन्ति? पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्जिकधिया। तदनन्तरं कन्नड भाषा गंजि, आंध्र भाषायां गंजि इति उच्यते। अन्नं गंजि, गंजि अन्नं गंजि। अतः तादृश गंजि इति भ्रान्त्या रात्रौ स्वेच्छया पिबन्ति इति। इत्युक्ते अत्र एवं शङ्करभगवत्पादैः अत्र एवं चकोरपक्षिणां विषये इतः पूर्वम् एनं श्लोकम् आरम्भे एव अहं श्रावितवान्। हंस पद्मवनं समीक्ष्यति इति। तदनन्तरं चक्रवाकपक्षिणः पर्यायपदानि एवं वर्तन्ते। टोकश्चक्रश्चक्रवाको रथाङ्गाह्वयनामकः इति। अत्र चक्रशब्देन उच्यते इति चक्रः। चकते तर्पयति प्रियाम् इति चक्रः। चकतृप्तो इति धातुः वर्तते।
यद्यपि अत्र अस्मिन् विषये भवद्भिः श्रुतमेव, अतः पुनः न कथयामि अधिकम्। अपि च कवयः काव्येषु चेम्पकभ्रमरयोः वैरं विरोधं वर्णयन्ति। चेम्पकभ्रमरयोः विरोधः इति कश्चन कविसमयः। अत चाम्पेयश्चेम्पको हेमपुष्पकः, चेम्पाख्यदेशे भवः चाम्पेयः इति, चेम्पयनुदेशे सञ्जातः इति। एवमत्र तदनन्तरं पद्मोत्पलशैवालानि कुत्र भवन्ति? पद्मोत्पलशैवालानि, पद्मानि उत्पलानि शैवालानि कुत्र भवन्ति? नदी जलाशयेषु भवन्ति। पद्मानि नद्यां भवन्ति वा? नैव भवन्ति। अयं विषयः आगतः, तथापि कवयः वर्णयन्ति चेत् सः कश्चन कविसमयः। अतः एनं विषयमपि अधिकं न कथयामि। तदनन्तरम् अत्र कश्चन श्लोकः, पिबन्ति मधुपद्मेषु भृङ्गाः केसरधूसराः हंसाः शैवालमश्नन्ति दिग्दैवमसमञ्जसम् इति कश्चन श्लोकः वर्तते। भृङ्गाः नाम भ्रमराः, धूसरधूलिताः भ्रमराः कमलेषु विद्यमानं मकरन्दं पिबन्ति। हंसाः तावत् किं खादन्ति? शैवालं खादन्ति। शैवालं हंसाः। नीरक्षीरविवेकः वर्तते हंसस्य, तादृशम् एकम् उत्तमं फलं वा न खादति शैवालम्। अतः कश्चित् कविः कथयति दिग्दैवम् असमञ्जसम्, एतत् सम्यक् नास्ति इति। यद्यपि हंसस्य अम्भोजिनी वनविहार विलासमेव इति भर्तृहरेः नीतिशतके कश्चन श्लोकः वर्तते। एवं हंसानां स्वभावः एवं वर्तते। तदनन्तरं यद्यपि रङ्गनाथवर्यैः सोमनाथदासवर्यैश्च अयं श्लोकः श्रावितः, अत्र कालिदासकाव्यानां व्याख्यानं चकार मल्लिनाथसूरिः प्रसिद्धः व्याख्याता वर्तते। सः कविसमयानां विषये तत्र व्याख्याने एवं लिलेख, स्त्रीणां स्पर्शात् प्रियङ्गो विकसति वकुलम् इत्येवं रूपेण अयं श्लोकः इतः पूर्वम् अत्र आचार्यैः श्रावितः एव। अतः पुनः अमुं विषयं न कथयामि अहम्। अत्र परन्तु एतत् किञ्चित् वक्तुम् इच्छामि। अत्र अशोकवृक्षः इतः पूर्वं श्रुतः एव भवद्भिः। अशोकवृक्षः कथं पुष्प्यते? पादताडनेन। वकुलपुष्पं गण्डूषेण, कुरुवकपुष्पम् आलिङ्गनेन, तिलकपुष्पं दर्शनेन वीक्षणेन, माकन्दपुष्पं मुखवायुना, चेम्पकपुष्पं हासेन, कर्णिकारपुष्पं नृत्येन, प्रियङ्गपुष्पं स्पर्शेन, नमेरुपुष्पं गानेन, मन्दारपुष्पं नर्मवाक्येन इत्येवं रूपेण अत्र पूर्वम् उक्तमेव वर्तते। परन्तु अत्र अस्माकम् अलङ्कारशास्त्रग्रन्थे कश्चन श्लोकः दृश्यते। अयं श्लोकः पूर्वं केनापि आचार्येण उक्तो वा? रक्तस्त्वं नवपल्लवैः इति। नो चेत् तं श्लोकम् उक्तं वा? तर्हि मास सर्वं तुल्यमशोक केवलमहं धात्रा स शोकः कृतः। तृतीयपादे वर्तते कविसमय, कान्तापादतलाहतिस्तव मुदे तद्वन्ममाप्यावयोः
సర్వం తుల్యమశోక కేవలమహం ధాత్రా సశోకః కృతః ఇది ఏవమత్ర అశోక వృక్షస్య అత్ర కవిసమయः వర్తతే. అతः పునః ఏనం శ్లోకం న కథయామి. తదనంతరం అశోకవృక్షే ఫలాని భవంతి ఇతి తావత్ వర్ణనం న కరణీయం ఇది పూర్వం ఉక్తవానేవ. అత్ర కించిత్ వక్తుం ఇచ్చామి. స్వర్ణరత్నాదీని పర్వతోత్పత్తిః. రత్నాని సర్వాణి సర్వస్మిన్ పర్వతే భవంతి వా? నైవ భవంతి. यदि तथा वर्णनं क्रियते चेत् स्वर्णानि रत्नानि च सर्वस्मिन् पर्वते. अतः एवं अत्र अयं कश्चन समयः वर्तते. अपि च इतोपि कश्चन कविसमयः मुक्ताहाराः मौक्तिकानि ताम्रपर्णी नद्यामेव लभ्यन्ते इति कश्चन कविसमयः इति. मौक्तिकहाराः मौक्तिकानि ताम्रपर्णी नद्यामेव लभ्यन्ते इति कश्चन कविसमयः. अपि च भवद्भिः इतः पूर्वं श्रुतमेव यशोहास पुण्यानि तेषां धावल्यवर्णनं धवलता वर्णनम् अयं कश्चन कविसमयः. यशः धवलं, हासः धवलः, पुण्यं धवलं. यद्यपि अत्र यशोहास पुण्यानि एतानि मूर्तपदार्थानि वा मूर्तवस्तूनि वा अमूर्तवस्तूनि वा? यशोहास पुण्यानि. अत्र वक्रतायां भवद्भिः पठितम् उदाहरणानि स्मर्यन्ते. हस्तापचेयं यशः, यशः अमूर्तम्. इतोपि अन्यद् उदाहरणं फुल्लेन्दी वरकाननानि नयने, नेत्रे सरोजाकराः इत्येवं रूपेण अत्र. तदनन्तरं नीलोत्पलानि दिवा विकसन्ति वा? नीलोत्पलानि राहुल, नीलोत्पलानि दिवा विकसन्ति वा? अतः एतादृशवर्णनं न करणीयम्. अयं कविसमयः नास्ति. तदनन्तरं मयूर नृत्यम् इति कस्मिन् ऋतौ वर्णनीयं? रचना वर्ष ऋतौ एव अयं कविसमयः. कोकिलगानं कस्मिन् ऋतौ? वसंत ऋतौ. कमलविकासः, कमलविकासः तदनन्तरं चन्दनवृक्षाः कुत्र वर्ण्यन्ते? कस्मिन् पर्वते? मलयपर्वते. तत्र कोशे पञ्चैते देवतरवो मन्दारः पारिजातकः सन्तानः कल्पवृक्षश्च पुंसि वा हरिचन्दनम् इति वर्तते. पञ्च देवतरवः वर्तन्ते. तत्र हरिचन्दनम् इति एकः वृक्षः वर्तते. तदनन्तरं नेत्राणि, नेत्रम् इति अस्ति. एतद् उपमेयं वा उपमानं वा? नेत्रम् उपमेयं. तर्हि नेत्रस्य कानि उपमानानि भवितुम् अर्हन्ति? एतत् सर्वं ज्ञातवन्तः. तर्हि वर्णाः? श्वेतवर्णो भवितुम् अर्हति वा? श्वेतः.
एवम् अत्र यद्यपि श्वेत श्याम कृष्ण मिश्राद्यनेकवर्णाः भवितुम् अर्हन्ति इति अत्र कश्चन कविसमयः वर्तते। सम्प्रति अत्र इतोपि उदाहरणानि अधुना दर्शयामि। शङ्करभगवत्पादैः विरचितायां सौन्दर्यलहर्यां कविसमयाः कुत्र कुत्र वर्तन्ते कांश्चन श्लोकान् कथयामि। कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्यास्तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी इत्यत्र अस्मिन् श्लोके कविसमयः कुत्र अस्ति इति तत्रैव कथयामि। अत्र पद्मानां बालसूर्येन बालसूर्यस्य वर्णः कीदृशः भवति? अरुणवर्णः भवति। बालसूर्यस्य प्रकाशः प्रातःकाले अत्र तादृश बालसूर्य आतपः अथवा रश्मयः किरणाः पद्मानि विकासयन्ति। अतः बालसूर्यः पद्मानि विकासयति। कवीनां मनोपद्मानि अपि तथा विकसन्ति, तथा सा भगवती विकासयति इति। एवमत्र मनोपद्मानाम् इति वर्तते। कवीनां मनांसि एव पद्मानि। वस्तुतः पद्मम् इति उपमानं वर्तते। कस्य अवयवस्य उपमानत्वेन भवति पद्मम्? इतः पूर्वम् उक्तं नेत्रस्य, परन्तु अत्र मनसः अपि उपमानत्वेन स्वीक्रियते अयं कविसमयः मनोपद्मानाम्। अतः अत्र कश्चन कविसमयः अत्र वर्तते। तदनन्तरम् अत्र तावदेव अधिकं न कथयामि, यत्र आवश्यकं तत्रैव कथयामि। तदनन्तरम् अयं श्लोकः वर्तते। भ्रुवौ यद्यपि सूर्यहेब्बारेण सर्वमपि दर्शितं, शरीरे विद्यमानाः सर्वेपि अवयवाः उपमेयभूताः वर्तन्ते, उपमानानि अन्यानि वर्तन्ते। अतः सौन्दर्यलहर्यां भगवत्याः मातुः परमेश्वर्याः पार्वत्याः एकैकोऽपि अवयवः शङ्करभगवत्पादैः वर्णितः वर्तते। लोके विद्यमानानि सर्वाण्यपि उपमानानि स्वीकृतानि। अधुना भ्रुवौ वर्ण्येते अस्मिन् श्लोके। भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गौ व्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतिगुणं धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे। वस्तुतः सा माता सर्वेषु लोकेषु विद्यमानानां सर्वेषां कष्टानि दुःखानि च दूरीकरोति सा भगवती पार्वती। अतः अत्र तस्याः भ्रुवौ कीदृश्यो वर्तेते इत्यत्र अस्माकं कविसमयः वर्तते। अत्र भ्रुवौ, भ्रूशब्दः कस्मिन् लिङ्गे भवति राहुल? भ्रूः भ्रुवौ भ्रुवः। तर्हि अधुना सूर्यभारेण उक्तं भ्रुवौ। अत्र तर्हि किम् उपमानं भवितुमर्हति? भ्रुवोः भ्रूः नाम का? भ्रूः नाम कस्मिन् वर्णे भवति? भ्रूः कृष्णवर्णे भवति। कृष्णवर्णे के भवितुम् अर्हन्ति?
कृमयः अथवा मक्षिकाः अथवा भ्रमरः। भ्रमः कस्मिन् वर्णे भवति? कृष्णवर्णे भवति भ्रमरः। अतः अत्र भ्रुवौ भुग्नी किञ्चित् भुवनभङ्गौ व्यसनिनी इति वर्तते। अत्र भगवत्याः भ्रुवौ भ्रमर सदृशे, भ्रमरः कृष्णवर्णः भवति, अतः अत्र तस्याः भगवत्याः भ्रुवौ तथा भ्रमरसादृश्यमत्र वर्णितमस्ति। एवमत्र कविसमयः। तदनन्तर श्लोकं पश्यामः। अह सूते सव्यं तव नयनमर्कात्मकतया त्रियामां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलित हेमाम्बुजरुचिः तृतीया ते दृष्टिर्दरदलित हेमाम्बुजरुचिः समाधत्ते संध्यां दिवसनिशयोरन्तरचरीम्। अत्र भगवत्याः दृशः वर्णिताः, दृष्टयः नेत्राणि वर्णितानि वर्तन्ते। भगवत्याः कति नेत्राणि? त्रीणि नेत्राणि। अत्र त्रयाणां नेत्राणां वर्णनं कृतं शङ्करभगवत्पादैः। भगवत्याः दक्षिणनेत्रं कीदृशं? सूर्यात्मकं वर्तते। दक्षिणनयनं सूर्यात्मकं, तत् दिवा सृजति। भगवत्याः वामनेत्रं चन्द्रात्मकं वर्तते, रात्रिं सृजति। इतोपि अन्यदवशिष्टमस्ति, तृतीयनेत्रम्। अतः अत्र तृतीयनेत्रस्य कार्यं किं वर्तते? दक्षिणनेत्रस्य तावत् दिवासर्जनं, वामनेत्रस्य तावत् रात्रिसर्जनं। तृतीयनेत्रस्य एवमत्र उच्यते। अत्र दिवसनिशय संध्यां दिवसनिशयोरन्तरचरीम् इति वर्तते। तृतीयनेत्रं तावत् दिवा रात्र्योः मध्ये स्थितां संध्यां सृजति, संध्यां सृजति इति। एवमत्र शङ्करभगवत्पादानां एतादृशः कश्चन कविसमयः। अत्र देवतानां तावत् नेत्राणि एतादृशानि, यद्यपि अन्यः कश्चन देवः देवता वा भवति चेत् कदाचित् नेत्रद्वयवर्णनमेव भवितुम् अर्हति। अत्र अर्धनारीश्वरः, अर्धं शरीरं भगवता शिवेन दत्तमिति मत्वा एवं त्रयाणां नेत्राणां वर्णनमत्र शङ्करभगवत्पादैः एवं कृतं वर्तते। तदनन्तर श्लोकं पश्यामः। सरस्वत्या सूक्तिरमृतलहरी कौशलहरीः पिबन्त्या शर्वाणि श्रवणचुलुकाभ्यामविरलं चमत्कारश्लाघा चलितशिरसः कुण्डलगनो जनत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते। अत्र कविसमयः कः वर्तते? वस्तुतः अत्र भगवत्याः परमेश्वर्याः मधुरवचनानि का शृणोति इत्युक्ते साक्षात् सरस्वती शृणोति इति। तर्हि भगवत्याः वचनानि कीदृशानि? अमृतप्रवाहतुल्यानि वर्तन्ते। भगवत्याः पार्वत्याः वचनानि सर्वदा आस्वादयति तानि मधुरानि वचनानि सरस्वती देवी। तर्हि यः कोऽपि किमपि कथयति चेत् प्रतिवचनं देयं खलु। प्रतिवचनं सम्यक् अस्ति वा नास्ति वा इति। तर्हि प्रतिवचनं साक्षात् सरस्वती देवी एव ददाति वा इत्युक्ते सरस्वती देव्याः
ఆభరణాన్ని కుండల కర్ణాభరణాన్ని యాని వర్తంతే కర్ణాభరణానాం జనత్కారాः శబ్దయः కర్ణాభరణశబ్దాः एव प्रतिवचनं यच्छन्ति इति एवम् अस्य श्लोकस्य भावः वर्तते। अत्र कविसमय प्रायः पूर्वमपि अत्र शरज्योत्स्ना शुद्धाम् इति श्लोके तत्र अन्तिमपादे शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्रानस्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निधते मधुक्षीरद्राक्षा मधुरिमधुरीनाः भनितयः मधुक्षीरद्राक्षा मधुरिमधुरीनाः भनितयः नाम वचनानि सर्वत्र अयं कश्चन कविसमयः वचनानि कीदृशानि इत्युक्ते मधुरवचनानि इति वस्तुतः अयं कविसमयः एवं तथा प्रसिद्धः एवं वर्तते। तदनन्तर श्लोकं पश्यामः। प्रकृत्या रक्तायास्तव सुदतिदन्तच्छदरुचेः प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागादरुणिमं तुलामध्यारोढुं कथमिव न लज्जेत कलया। सूर्यहेब्बार् महोदयेन उक्तं तत्र विद्रुमफलम् इत्युक्ते विद्रुमफलं किं भवितुमर्हति? ओष्ठस्य अधरस्य च कः उपमानं भवितुमर्हति? सूर्यहेब्बार् महोदयेन उक्तं कस्य अवयवस्य किं किम् उपमानं भवितुमर्हति? ओष्ठयो बिम्बफलं वस्तुतः भगवत्याः परमेश्वर्याः सहजतया एव अधरोष्टौ अधरोष्टौ रक्तौ एव वर्तेते, परन्तु तस्य तयोः अत्र अन्यद् उपमानम् आवश्यकं भवति वा? अत्र शङ्करभगवत्पादाः एवं वर्णयन्ति बिम्बफलापेक्षया भगवत्याः अधरोष्ठयोः एव तादृशं बिम्बफलापेक्षया रक्तत्वम् अधिकं वर्तते। तद्वारा एव इतोपि कदाचित् प्रतीपालङ्कारः वर्तते। प्रतीपमुपमानस्य उपमेयत्ववर्णनं त्वल्लोचनसमं पद्मं त्वल्लोचनसमं पद्मं। तर्हि अत्र भवत्याः नेत्रं त्वल्लोचनसमम्। अत्र उपमेयं किम्, उपमानं किम्? पद्मं प्रतीपालङ्कारे त्वल्लोचनसमं पद्मं त्वद्वक्त्र सदृशो विदुः। पद्मं कीदृशम् इत्युक्ते भवत्याः नेत्रसदृशम् इति वर्तते। अतः तादृशस्थले प्रतीपालङ्कारः। अत्र एवमत्र कश्चन कविसमयः भवद्भिः अत्र पूर्वं श्रुतः एव अयम्। अत्र भगवत्याः वर्णने अयं वर्तते। अयं श्लोकः पूर्वं श्रावितः एव। स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतामिति पूर्वं श्लोकः अयं श्रावितः। तदनन्तरं पश्यामः। कराग्रेण स्पृष्टं तुहिनगिरिना वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुकुरवृन्तं गिरिसुते कथंकारं ब्रूमस्तव चुबुकमौपम्यरहितम्।
अत्र कविसमयः कः वर्तते इत्युक्ते एकत्र मुखम् इति दर्पणः अत्र चुबुकम् अत्र मुखमुकुरवृन्तं तृतीयपादे करग्राह्यं शम्भोर्मुखमुकुरवृन्तम् इत्यत्र। हे भगवती हे पार्वती वस्तुतः यः कोऽपि पिता पुत्रीं तावत् अत्र एवं हस्तेन अत्र एवं संस्थाप्य एवं सम्बोधयति तथा अत्र अयम् अर्थः वर्तते। अदरपाने वस्तुतः अत्र किमस्ति हिमगिरि वृन्तं गिरिसुते इति पदमस्ति। गिरिसुते इत्युक्ते अत्र कैलासपतिः। कैलासपतिना कैलासपतिः कः भवति शिवः। शिवेन अत्र तर्हि इमवान् नास्ति शिवेन मुहुर्मुहुः एवम् अत्र कृतम् इति अतः तादृश मुखदर्पणसदृशः अन्यः कोऽपि नास्ति। इत्युक्ते अस्मिन् श्लोके चुबुकवर्णनं कृतं वर्तते भगवत्याः चुबुकवर्णनं वर्तते। चुबुकं कीदृशम् इति वर्णयितुम् अन्यत् किमपि उपमानं नास्ति इति। कथंकारं ब्रूमः तव चुबुकमौपम्यरहितं भगवत्याः चुबुकं वर्णयितुम् अन्यत् उपमानमेव नास्ति तादृशं भगवत्याः चुबुकं। परन्तु अत्र अस्माकं कविसमये कुत्र वर्तते इत्युक्ते मुखमुकुरवृन्तं। मुकुरः नाम दर्पणः इत्यर्थः। दर्शने मुकुरादर्शम् अत्र किमस्ति मुकुरादर्शः दर्पणे मुकुरादर्शः इति कोशः। दर्पणः मुकुरः आदर्शः इति पर्यायपदानि। इत्युक्ते अत्र एवं मुखं दर्पणेन सह अत्र वर्ण्यते इति कारणात् मुखमुकुरयोर्मध्ये अत्र कश्चन कविसमयः। मुखमुकुरयोर्मध्ये मुकुरः नाम दर्पणः एवम् अयं कश्चन कविसमयः। तदनन्तरं समं देवि स्कन्दद्विपवदनपीतं स्तनयुगम् अत्र किञ्चित् कश्चन दोषः अस्ति इति भाति। तवेदं न खेदं हरतु सततं प्रस्नुतमुखं यदालोक्य शङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्भ परिमृशति हस्तेन झटिति। हस्तेन झटिति अत्र कविसमयः कः इति अत्र पश्यामः। हे भगवती हे मातः भवत्याः स्तनद्वयं दृष्ट्वा कुम्भौ इति सन्देहं प्राप्य विनायकः स्वकुम्भस्थलं परितः पश्यति इति। वस्तुतः विनायकस्य शुण्डः भवति खलु। विनायकः पुत्रः भगवत्याः स्तनद्वयं दृष्ट्वा वस्तुतः मम शुण्डः वा इति सन्देहं प्राप्नोति इति। तदा सन्देहं प्राप्य मम कुम्भस्थलं मम निकटे एव अस्ति वा इति सः परिशीलनं करोति। तादृशसन्निवेशः हासं जनयति इति शङ्करभगवत्पादः एवं वर्णयति। इत्युक्ते अत्र भगवत्याः यत् स्तनद्वयं गणपतिकुमारस्वामिभ्यां स्वीकृतं नाम अत्र क्षीरपानं कृतं वर्तते। तादृशं भगवत्याः स्तनद्वयं क्लेशान् दूरीकरोतु इति अस्य श्लोकस्य भावः वर्तते। अत्र अस्माकं कविसमयः कुत्र वर्तते यद्यपि अत्र भगवत्याः स्तनद्वयं वर्णितं। भगवत्याः स्तनद्वयं गणपति कुमारस्वामिभ्यां यस्मिन् स्तनद्वये क्षीरं पीतं वर्तते तादृशं स्तनद्वयं भवतां सर्वेषां क्लेशान् दूरीकरोतु
इति अत्र भावः। अस्माकम् अपेक्षितविषयः कः कविसमयः इत्युक्ते अत्र स्तनौ यौ वर्तेते वस्तु अत्र कुम्भसादृश्यं कल्प्यते। अत्र गजकुम्भौ अत्र गजकुम्भसदृशौ स्तनौ इति अत्र कविसमयः। यद्यपि सूर्येण अत्र दर्शितेषु अत्र एवम् अयं विषयः अपि आगतः वर्तते। तदनन्तरं पश्यामः वहत्यम्बस्तम्बे रमदनुज कुम्भप्रकृतिभिः समारब्धा मुक्ता मणिभिरमलां हारलतिकां कुचा भोगो बिम्बाधर रुचिभिरन्तश्य बलितां प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमिवते। अत्र कः भावः इत्युक्ते गजासुर संहारं भवन्तः जानन्ति खलु। विनायक चतुर्थौ व्रतकथामपि शृण्वन्ति भवन्तः। परमेश्वरः गजराक्षसं गजासुरं हत्वा तस्य कुम्भस्थलम् आनीय कर्पूराभरणयुक्तं मौक्तिकमणिहारं भवत्याः कुचमण्डले अलङ्काररूपेण स्थापितवान् इति। तदनन्तरं एकः विषयः। तदनन्तरं कुचाभोगो बिम्बाधर रुचिभिरन्तश्य बलितां। तदनन्तरं बिम्बाधर रुचि बिम्बफल सदृशस्य भवत्याः अधरस्य रक्तकान्तिभिः अत्र शिवात् कीर्तिं प्रतापञ्च धरति इति वदस्ति इति अत्र उत्प्रेक्षा वर्तते, उत्प्रेक्षालङ्कारः वर्तते। यद्यपि अत्र अयमाशयः वर्तते, परमेश्वरः तावत् गजराक्षसस्य कुम्भस्थलम् आनीतवान्। आनीय भगवत्याः कुचमण्डले अलङ्काररूपेण स्थापितवान्। भगवत्याः बिम्बफलसदृशस्य अधरस्य कान्तयः बहिः कान्तयः याः वर्तन्ते, कान्तयः नाम अत्र रक्तकान्तयः कीर्तिं प्रतापञ्च धरन्ति इति एवम् अस्य श्लोकस्य भावः। अस्माकम् अत्र अपेक्षितः कविसमयः कुत्र वर्तते इत्युक्ते अत्रापि कुचमण्डले किं स्थापितवान् इत्युक्ते गजकुम्भाभरणं। गजकुम्भ इत्युक्ते गजासुर कुम्भस्थलम् आनीय स्थापितवान् इत्येव अत्र अयं कविसमयः। तदनन्तरं पश्यामः अनन्तरश्लोकं हरक्रोधज्वालावलिभिरवलीढेन वपुषा गभीरेते नाभीसरसि कृतसङ्गो मनसिजः समुत्तस्थौ तस्मादचलतनये धूमलतिका जनस्तां जानीते तव जननि लोमावलिरिति। अत्र कः भावः इत्युक्ते शिवस्य क्रोधाग्निना भस्मीभूतः वर्तते मन्मथः। यस्य कस्यापि वस्तुतः अत्र चुल्याम् अस्माकम् अङ्गुली वा हस्त वा कदाचित् ज्ञात्वा वा अज्ञात्वा वा यदि पतति चेत् व्रणं भवति, तदानीं किमपि झटिति करणीयं भवति। शिवस्य क्रोधाग्निभिः यदा मन्मथः भस्मीभूतः वर्तते तदानीं भगवत्याः
नाभिः एव सरः भगवत्याः नाभिः एव सरः नाभि सरसि पतित्वा स्वशरीरं रक्षितवान् इति नाम भगवतः शङ्करस्य क्रोधाग्निभिः भस्मीभूतः मन्मथः भगवत्याः नाभिसरसि पतितः किमर्थं पतितः यः कोऽपि अग्नौ भवति चेत् सः जले पतति चेत् तस्य रक्षणं भवति अतः भगवत्याः नाभिः एव सरः इति नाभि इति सरसि सः पतितः तस्मिन् समये नाम नाभिसरसः अथवा नाभिसरसि पतित्वा स्वशरीरं रक्षितवान् इत्येवम् अत्र वर्णनं कृतमस्ति अत्र भगवत्याः नाभिः वर्णिता अस्मिन् श्लोके अस्माकं कविसमयः कुत्र वर्तते वस्तुतः नाभिः सरः इत्युक्ते बृहत् खलु तटाकः जलाशयः सरः बृहत् भवति नाभिसरः इत्यत्रैव अस्माकं कविसमयः वर्तते अस्मिन् श्लोके नाभिः एव सरः सः कविसमयः अयं कश्चन तदनन्तरम् इतोपि समयः अस्ति खलु यद्यपि सौन्दर्यलहर्यां बहवः श्लोकाः इतोपि वक्तुम् अत्र वर्तन्ते परन्तु कांश्चन श्लोकान् शिवानन्दलहर्यां स्थितान् वर्णयामि अत्र कथयामि किमर्थम् इत्युक्ते कदाचित् समयः पर्याप्तः न भवेत् तदनन्तरं कविशिक्षा विषये किञ्चित् कथयामि भवतां मध्ये बोर् न भवेत् शिवानन्दलहर्यामपि स्थितान् श्लोकान् कांश्चन शृण्वन्तु अत्र गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्थं जडमतिः समर्प्यैकं चेतः सरसिजमुमानाथ भवते सुखेनावस्थातुं जन इह न जानाति किमहो वस्तुतः वयं तावत् भगवतः दर्शनार्थं गच्छामश्चेत् अथवा गृहे पूजां कुर्मः चेत् कानिचन पुष्पाणि अस्माकं न पर्याप्तानि बहूनि पुष्पाणि आवश्यकानि इत्येव अस्माकं मनः इच्छति द्वित्राणि पुष्पाणि पर्याप्तानि न भवन्ति परन्तु शङ्करभगवत्पादाः कथयन्ति मानवाः कीदृशाः सन्ति पुष्पेभ्यः पुष्पाणि प्राप्तुम् अरण्यानि विविधस्थलानि बहूनि भ्रमन्तः एव भवन्ति परन्तु मानवः तावत् मनः इति पद्मं परमेश्वराय अर्पयामि इति कोऽपि न चिन्तयति समर्प्यैकं चेतः सरसिजमुमानाथ भवते इति एवम् अत्र अस्माकं कविसमयः वर्तते शिवानन्दलहर्यां मन एव पद्मं मनः इति पद्मं परमेश्वरस्य पादारविन्दयोः अर्पयामि इति कोऽपि न चिन्तयति सामान्यपद्मानि अर्पयामि इति धिया बहूनि अरण्यानि तटाकस्थलानि नदीस्थलानि भ्रमति इति शङ्करभगवत्पादाः एवं कथयन्ति तदनन्तर श्लोकं श्रावयामि तत्र मन एव पद्मम् इत्यत्र तत्र कविसमयः सदा मोहाटव्यां चरति युवतीनां कुचगिरौ नटत्याशा शाखा स्वटति झटिति स्वैरमभितः कपालिन् भिक्षो मे हृदयकपिमत्यन्त चपलं दृढं भक्त्वा बद्ध्वा शिव भवदधीनं कुरु विभो वस्तुतः अत्र मनः कीदृशं भवति यद्यपि मनसः उपमानं किं भवति इत्युक्ते पूर्वं भवद्भिः ज्ञातं पद्मम् इति ज्ञातं परन्तु केचन कथयन्ति लोके मनः इति कीदृशम् इत्युक्ते मर्कटोपि भवति मनः मर्कटसदृशं यदा कदापि कुत्र वा भवितुम् अर्हति अतः एतादृश संसार अरण्ये मनः चञ्चलं सतु स्वैरविहारं करोति
సంసారారణ్యే మనః చంచలం తత్ యథేచ్ఛం విహరతి భ్రమతి. వస్తుతः ఇతో శంకర భగవత్పాదాः కథం కథయంతి అస్మాన్ సర్వానపి శంకర భగవత్పాదాः అస్మిన్ శ్లోకే ఉపదిశంతి. కుత్ర మనః భ్రమతి ఇత్యుక్తే యువతీనాం కుచగిరిషు భ్రమతి ఇతి ఏవం శంకర భగవత్పాదాः ఇతం వర్ణయంతి. అతః అత్ర నటత్యాశాఖా స్వటతి జటితి స్వైరమభితః యథేచ్ఛం స్వైర విహారం కరోతి యువతీనాం గిరిషు స్తనగిరిషు ఇది. అతః కపాలిన్ భిక్షో మే హృదయకపి మత్యంత ఇత్యుక్తే తథా మనః యథా న గచ్చేత్ భవతః పాదారవిందయోః యథా భవేత్ తథా మాం అనుగృహ్ణాతు ఇది ఏవం రూపేణ అత్ర అస్మాకం అపేక్షిత కవి సమయः కుత్ర వర్తతే యువతీనాం కుచగిరౌ. పూర్వమపి అయం కవి సమయः ఆగతः వర్తతే. కుచాः एव गिराः. गिराः नाम गिराः वा गिरयः वा? गिरयः. गिरिः गिरि गिरयः इकारान्त शब्दः. कुचाः एव गिरयः. अत्र तावत् कुचगिरौ इति सप्तमी विभक्तौ पदं वर्तते. अतः अत्र कुच एव गिरिः कुचगिरिः तस्मिन् कुचगिरौ इति एवम् अत्र स्त्रीणां कुचयोः उपमानं गिरिः पर्वतः भवितुम् अर्हति. एवम् अत्र अयं कविसमयः. तदनन्तरं पश्यामः अपरं शिवानन्दलहर्यां कारुण्यामृतवर्षिणं घनविपद्ग्रीष्मच्छिदाकर्मठं विद्यासस्य फलोदयाय सुमनः संसेव्यमिच्छाकृतिं नृत्यद्भक्तमयूरमद्रिनिलयं चञ्चज्जटामण्डलं शंभो वाञ्छति नीलकन्धर सदा त्वां मे मनश्चातकः इत्यत्र कविसमयः वर्तते. मनश्चातकः इतः पूर्वं वस्तुतः मनसः उपमानं किं भवितुमर्हति इत्युक्ते इतः पूर्वं भवद्भिः कमलमिति ज्ञातम्. इतोपि पूर्वस्मिन् श्लोके मनसः इतोपि संप्रति मनः इति चातकः. अयं कविसमयः कश्चन मन त्वां मे मनश्चातकः. चातकपक्षिणः विषये उदाहरणानि बहूनि पूर्वं श्रुतान्येव भवद्भिः. यस्तन दिने अत्र रे रे चातक सावधान मनसा मित्रक्षणं श्रूयताम् अम्बोदा बहवो वसन्ति गगने सर्वेऽपि नैतादृशा वृष्टिभिरार्द्रयन्ति इति गर्जन्ति. अत्र शंकर भगवत्पादाः एवं कथयन्ति मम मनः चातकपक्षी यथा नीलमेघमेव वाञ्छति. वस्तुतः चातकपक्षी जलसहितं मेघमेव वाञ्छति, जलरहितं मेघं न वाञ्छति. चातकपक्षी एवं एवं अत्र एवं तद्वदेव अस्माकं तर्हि अत्र कविसमयः कुत्र इत्युक्ते मनश्चातकः इत्यत्रैव. तदनन्तरम् अग्रिमश्लोकं पश्यामः. अयं श्लोकः पूर्वं श्रावितः हंसः पद्मानं समीच्यते पुनः आगच्छति. तदनन्तरं मार्गावर्तित. यद्यपि अयं श्लोकः श्रावणीयः, कविसमयः कदा कथं भवितुम् अर्हति इत्युक्ते कविः एव जान. शङ्करभगवत्पादैः कति काव्यानि कति स्तोत्राणि लिखितानि इति गणयितुमपि न शक्यन्ते. अत्र पश्यामः अद्भुतः अयं श्लोकः कस्यचन भक्तस्य तिन्न नामकस्य भक्तस्य विषये श्लोकः पूर्वं भवद्भिः श्रुतः एव इति मन्ये. मार्गावर्तित पादुका पशुपते रंगस्य कूर्चायते गंडूशाम्बुनिषेचनं पुररिपोर्दिव्याभिषेकायते किंचिद्भक्षित मांसशेषकबलं नव्योपहारायते
భక్తిః కిం న కరోత్యహో వనచరో భక్తావతంసాయతి. వస్తుతः కవిసమయ కథం భవతి ఇత్యుక్తే వస్తుతः శివస్య అభిషేకం కుర్మః ఖలు వయం. శివస్య పరమేశ్వర లింగస్య అభిషేకం కుర్మః. కేన కుర్మః? జలేన వా క్షీరేణ వా దద్నా వా ఇక్షురసేన వా ఘృతేన వా పంచామృతైః వయం అభిషేకం కుర్మః. పరంతు కశ్చన భక్తः తిన్నడు ఇది కశ్చన భక్తः శ్రీకాళహస్తీశ్వర దేవాలయే కశ్చన భక్తः ఆసీత్. సహ తావత్ యది అద్యతనం మాలిన్యం నిష్కాస్య లింగస్య శుద్ధీకరణం యథా భవేత్ తథా కర్తుం కిం వస్తు వయం స్వీకుర్మః. పరంతు సహ భక్తः కిం కృతవాన్ ఇత్యుక్తే శివస్య శరీరే ఇత్యుక్తే లింగస్య ఉపరి किं अस्माकं मार्जनी भवति खलु. मार्जनी कदाचित् समीचीन वस्त्रेण वयं किञ्चित् शुद्धीकुर्मः, शुभ्रतां कुर्मः, स्वच्छं कुर्मः. सस्य पादुकां स्वीकृत्य पशुपतेः भगवतः शङ्करस्य शुद्धिं स्वच्छतां करोति इति. तथा कर्तुं शक्यते वा? मार्गावर्तित पादुका. सा पादुका कीदृशी अस्ति? सर्वत्र भ्रमणेन दूषिता सा धूलिधूसरिता पादुका भगवतः शङ्करस्य अंगस्य शरीरस्य कूर्चायते, मार्जनीवत् आचरति. गण्डूशाम्बुनिषेचनं पुररिपोर्दिव्याभिषेकायते. गण्डूषजलं वस्तुतः नद्यां वा कूपे वा तटाके वा स्थितं जलं स्वीकृत्य अभिषिञ्चामः वयं. परन्तु अत्र फूत्कारः मुखे जलं संस्थाप्य एवम् अभिषेकं कृतवान् इति. भगवान् इच्छति वा तथा करोति चेत्? परन्तु कविसमयः गण्डूशाम्बुनिषेचनं पुररिपोर्दिव्याभिषेकायते. गण्डूषजलेनैव अभिषेकः भवति चेत् तद् भगवतः दिव्याभिषेकः जातः इति. तर्हि नैवेद्यं समर्पयामः खलु वयं, फलानि वा अथवा अन्यत् किमपि. परे सः किं समर्पिता? किञ्चित् भक्षित मांसशेषकबलं नव्योपहारायते. सः अरण्ये किराताः किं खादन्ति? मांसं खादन्ति. सः किञ्चित् मांसं खादित्वा अवशिष्टं स्यूते स्थापयित्वा आगतवान्. तत्र उच्छिष्टं किञ्चित् भुक्त्वा अवशिष्टं मांसं भगवते शङ्कराय निवेदनं कृतवान् इति. तद् भगवतः शङ्करस्य नव्योपहारायते. सः नैवेद्यत्वेन सम्यक् स्वीकरोति इति. अत्र भक्ति किं न करोत्यहो वनचरो भक्तावतंसायते. तस्य भक्तिः एतादृशी वर्तते. भगवान् एतत् सर्वमपि कथम् अङ्गीकरोति इत्युक्ते तादृशः भक्तः कोऽपि न भवति. अर्थात् कीदृशः सः भक्तः भवन्तः जानन्ति वा? तस्य भगवतः लिङ्गस्य शङ्करस्य एकस्मात् नेत्रात् रक्तं स्रवति. अयं तावत् किम्, अयो भगवतः शङ्करस्य नेत्रात् रक्तं स्रवति इति मत्वा एकं नेत्रम् उत्पाट्य स्थापितवान्. कोऽपि तथा स्थापयितुं मानवः इच्छति वा? निष्कास्य इतोपि अन्यस्मात् नेत्रात् इति पुनः रक्तम् आगच्छति. पुनः स्वस्य नेत्रम् उत्पाट्य पुनः शङ्करस्य अपरं नेत्रं स्थापितवान्. तादृशी भक्तिः अस्ति चेत् परमेश्वरः तदा किमपि न गणयति इति. वस्तुतः तस्मिन् सन्दर्भे शङ्करभगवत्पादाः कथम् अत्र कविसमयः इत्युक्ते यद्यपि अत्र सत्यभूतः विषयः, अत्र कविसमयाः अपि सत्याः भवन्ति असत्याः अपि भवन्ति. परन्तु अत्र कविसमयः सत्यः. किमर्थम् इत्युक्ते साक्षात् सः भक्तः तदा कृतवान्. अतः सत्यभूतः कविसमयः इति स्वीकर्तुं शक्यते. पुनः अयमेव विषयः अन्यत्रापि अन्वेति इति वक्तुं न शक्यते. यदि तादृशः भक्तः यदि भवति चेदेव एवं तथा भवितुम् अर्हति. तदनन्तरं पश्यामः किमस्ति इति.
प्रायः एतावत्पर्यन्तं शिवानन्दलहर्यां स्थितानि कानिचन उदाहरणानि तेषु अत्र कविसमयान् कांश्चन अत्र भवतां पुरस्तात् दर्शितवान्। इतः परम् अत्र कविशिक्षा विषये किञ्चित् वक्तुं शक्नोमि वा? समयः अस्ति वा? समयः अस्ति। कवि अत्र पश्यन्ति। इतः परं तावत् प्रायः संस्कृते एव भवति। साक्षात् ततः अहं फोटो स्वीकृत्य आन्ध्रभाषां तथा स्थापित। अधुना तावत् संस्कृते कविशिक्षा इत्युक्ते भवद्भिः तावत् एतद् अधिगतं वर्तते। दिनद्वयात् दिनत्रयात् तत्र गणाः अनुष्टुप्श्लोकः कथं रचनीयः इत्येवम् एतादृशं किञ्चित् भवद्भिः अभ्यस्तं वर्तते। ततः परं किं करणीयम् इति अत्र किञ्चित् उच्यते। काव्यरचनां चिकीर्षुः आदौ किं कुर्यात्? काव्यं लेखितुम् इच्छति कश्चित्, सः किं कुर्यात्? आदौ साहित्यवेत्तुः निकटे काव्यरचनाभ्यासं कुर्यात्। यद्यपि भवन्तः काव्यज्ञशिक्षयाभ्यासः इति काव्यकारणे भवद्भिः पठितमेव वर्तते। आदौ तावत् साहित्यवेत्तुः निकटे उपविश्य काव्यरचनाभ्यासं कुर्यात्। केवलम् अत्र न्यायशास्त्रे प्रवीणं तार्किकं केवलं व्याकरणशास्त्रे पारावारपारीणं वैयाकरणं वा गुरुरूपेण न स्वीकुर्यात्। किमर्थं? तार्किक वैयाकरणौ काव्यरचना विकासाय विघ्नहेतुः वर्तेते इति अहं न कथयामि। क्षेमेन्द्रः कविकण्ठाभरणे कथयति। अस्मिन् श्लोके कुर्वीत साहित्य विरस्सकाशे श्रुतार्जनं काव्य समुद्भवाय न तार्किकं केवल शाब्दिकं वा कुर्यात् गुरुं सूक्ति विकास विघ्नम् इति वर्तते। अतः आदौ यः काव्यं लेखितुम् इच्छति सः कस्य निकटे उपविश्य अभ्यासं कुर्यात्? साहित्यवेत्तुः समीपे उपविश्य, न तु तार्किक वैयाकरणयोः निकटे। एवं तदनन्तरम् अत्र अनन्तरम् उच्यते रसे तन्मयताङ्गतस्य गुणे गुणे हर्षवशीकृतस्य विवेकसेकस्वकपाकभिन्नं मनः प्रसूतेऽङ्कुरवत् कवित्वम् इति। प्रतिरसं तन्मयत्वं प्राप्तवतः प्रतिगुणम् आनन्देन वशीकृतस्य जनस्य मनसः अथवा मनः विवेकजलेन स्वपाकात् भिन्नं कवित्वम् अंकुर इव आविर्भवति अथवा आविर्भावयति। नाम अयम् आशयः वर्तते। यथा जलेन आर्द्रीकृतं बीजं छिन्नं भूत्वा अंकुरम् उत्पादयति, तथैव मनः विवेकमिति आर्द्रजलेन भेदितं भूत्वा कवित्वम् इति अंकुरम् उत्पादयति इति एवम् अस्य श्लोकस्य अत्र आशयः वर्तते। तदनन्तरं पश्यामः। पठेत् समस्तान् किल कालिदास कृत प्रबन्धानितिहासदर्शी काव्याधिवास प्रथमोद्गमस्य। तत्र अनन्तरं किं पदमस्ति? अत्र कश्चन दोषः अस्ति। क्षे इति अस्ति, क्षी इति भवेत्, क्षिपेत् इति भवेत् इति मन्ये। क्षिपेत् पुरस्तार्किक गन्धमुग्रम् इति अत्र कालिदासेन अस्मिन् श्लोके कालिदासेन विरचितानि काव्यानि आदौ पठनीयानि। पठित्वा रामायण महाभारते सम्यक् परिशीलयन् पुरतः स्थितं प्रथमतया अंकुरितं काव्यसुगन्धं भयंकरात् तार्किकगन्धात् रक्षेत्। इत्युक्ते वस्तुतः एवं लोके वयम् अनुभवामः।
तार्किकाः कवयः नैव भवन्ति, कवयः तार्किकाः नैव भवन्ति। अतः तार्किकेभ्यः शास्त्रज्ञेभ्यः वैयाकरणेभ्यश्च दूरे भवेत् यः काव्यं लेखितुम् इच्छति इति एवम् अत्र आशयः वर्तते। अतः तार्किक अत्र उच्यते पुनः तार्किक दुर्गन्धात् कविता सुगन्धं रक्षेत् आदौ। अयम् आशयः वर्तते। कठिनं तर्कशास्त्रं पुनः उच्यते अन्ते कठिनं तर्कशास्त्रम् अधीयानस्य काव्यरचना प्रायः अतिकठिना एव। तथैव कवित्वं लिलिखिषोः तर्कशास्त्राध्ययनमपि कष्टतरमेव। अतः कवित्वं लिलिखिषुः लेखितुमिच्छुः तर्कशास्त्रमार्गे नैव गच्छेत् इति। भवन्तः सर्वेपि साहित्ये एव सन्ति, अतः श्लोकान् रचयन्त्येव। तार्किकेभ्यः वैयाकरणेभ्यः दूरे सन्त्येव भवन्तः। तत्र कविता पुनः कविता कं वृणीते, कविता कम् इच्छति इत्यस्मिन् विषये अत्र क्षेमेन्द्रः कविकण्ठाभरणे इत्थं कथयति पश्यामः। यद्यपि अत्र अस्माकं तावत् शास्त्रज्ञानाम् उपरि आदरः अस्त्येव, परन्तु सः एवं कथयति कविता कं वृणीते नैव व्याकरणज्ञमेति पितरं न भ्रातरं तार्किकं दूरासङ्कुचितैव गच्छति पुरश्चण्डालवच्छान्दसात् मीमांसा निपुणं नपुंसकमिति ज्ञात्वा निरस्तादरात् काव्यालङ्करणज्ञमेव कविता कन्या वृणीते स्वयं। कविता इति कन्या वैयाकरणं पिता इति मन्यते इति। कविता इति कन्या नैयायिकं सोदरः इति मन्यते इति। कविता इति कन्या मीमांसकं नपुंसक इति मत्वा अनादरेण तान् सर्वानपि वैयाकरण नैयायिक मीमांसकान् न्यकृत्य काव्यालङ्कारणवेत्तारम् अत्र वर्तते। काव्यालङ्करणज्ञमेव कविता कन्या वृणीते स्वयम्। आलङ्कारिकमेव सा कविता इति कन्या वरयते वृणीते इति। एवमत्र अयम् आशयः वर्तते। वैयाकरण तार्किक छान्दस मीमांसकादयः कवितारस परिज्ञान विहीनाः वर्तन्ते। अलंकार शास्त्रज्ञाः तावत् कविता रसज्ञाः। अतः कविता इति कन्या रसज्ञान् आलंकारिकान् एव अभिलषति इति अत्र आशयः। एवमत्र अपि च इतोपि विषयः वर्तते। नूतनतया काव्यरचनाभ्यासं कर्तुम् इच्छुः तदेकमनसा महाकवेः परिचारकरूपेण भवेत्। पदे पादे पादशेषे च काव्यं पूरयितुम् इच्छां मुहुर्मुहुः दर्शयेत्। एतादृशाभ्यासः सूर्य हेब्बार् महोदयेन कारितः वर्तते। अनुष्टुपदानि दत्वा एकः पादः पूरणीयः इति। तद्वत् अत्र महाकवेः सकाशे शुश्रूषां कुर्वन् तस्य काव्यरचनाकरणसमये लब्धे अवकाशे सति पदं पादं वा पूरयन् भवेत्। स एव अत्र श्लोके उच्यते। महाकवेः काव्य नवक्रियायै तदेकचित्तः परिचारकस्यात् पदे च पादे च पदावशेष संपूरणे च मुहुराददीत। अयं विषय अभ्यासः यस्तनदिने भवद्भिः कृतः एव। पदानि स्वीकृत्य पादपूरणं कृतं वर्तते। तदनन्तरं किं करणीयं? कवित्वं लेखितुमिच्छुः प्रारम्भदशायां कवित्व अभ्यासार्थम् अर्थसहितैः अर्थरहितैर्वा पदैः अर्थसहितैः अर्थरहितैर्वा वाक्यैः यैहिकैरपि पदैः वृत्तपद्यानि पूरयेत्। तथैव अत्र प्राचीनश्लोकं
यं कमपि स्वीकृत्य तत्र अर्थपरिवर्तनं विना स्थितेषु पदेषु अन्यानि नूतनानि पदानि प्रयुज्य श्लोकं पूरयेत्। कथमित्युक्ते इतः परं पश्यन्ति तत्र ज्ञातं श्लोकमेव, यद्यपि अत्र भवद्भिः अयं श्लोकः ज्ञातः बहुवारं श्रुतश्च, अस्यां कार्यशालायां च वागर्थाविव सम्पृक्तश्लोकः अस्ति खलु। यदि क्षेमेन्द्रः कथयति तमेव श्लोकं स्वीकृत्य तत्र स्थितानि पदानि निष्कास्य अन्यानि पदानि संस्थाप्य श्लोकान् रचयन्तु, एतादृशम् अभ्यासं कुर्वन्तु इति क्षेमेन्द्रः कविकण्ठाभरणे कथयति। वागर्थाविव सम्पृक्तौ इति अस्ति खलु। अत्र यदि प्रथमपादे परिवर्तनं शब्दपरिवर्तनमेव, वान्यर्थाविव सम्पृक्तौ, वागर्थाविव इत्यत्र वान्यर्थाविव सम्पृक्तौ, तदनन्तरं संयुक्तौ इति पद अन्यत् पदं वागर्थ प्रतिपत्तये, द्वितीये श्लोके वान्यर्थ प्रतिपत्तये, तृतीये पादे जगतो जनकौ वन्दे। एवमेव प्रतिश्लोकं स्वीकृत्य तत्र केवलं पदपरिवर्तनं कृत्वा एतादृशम् अभ्यासं कुर्वन्ति चेत् अत्र झटिति कवित्वम् आयाति इति अहं न कथयामि, क्षेमेन्द्रः कथयति। इत्येवं प्रकारेण प्रसिद्धं श्लोकं सः दर्शयित्वा एवं कथयति क्षेमेन्द्रः। तदनन्तरं इतोपि समयः अस्ति खलु, अपि च तदनन्तरं एवं रूपेण अत्र प्रसिद्धान् श्लोकान् स्वीकृत्य एवम् अभ्यासं कुर्वन्ति चेत् भवतां कवित्वाभ्यासः भवति। तदनन्तरं किं करणीयमिति क्षेमेन्द्रः कथयति। अत्र सुखविरतिशयार्थी वाक्चमत्कारलोभात्, भवतां तावत् एतादृश अभ्यासः जायते। अत्र वागर्थः सम्पृक्तो एतादृश श्लोकं स्वीकृत्य अन्यानि पदानि संस्थाप्य एवं प्रतिदिनं कुर्वन्ति चेत् अभ्यासः, कवित्वाभ्यासः जातः इत्येव। तदनन्तरं किं करणीयम् इति क्षेमेन्द्रः अधुना कथयति। सुखविरतिशयार्थी वाक्चमत्कारलोभात् अभिसरति मनोज्ञे वस्तुशब्दार्थसार्थे, भ्रमर इव वसन्ते पुष्पकान्ते वनान्ते, नवकुसुम विशेषा मोदमास्वादलोलः। अर्थात् अत्र वसन्तर्तौ पुष्पमये मनोहरे वने नवीनानां पुष्पाणां विशेष परिमलास्वादने लोलुपः भ्रमरः यथा भ्रमति। अधुना तर्हि वागर्थाविव प्रथमपादस्य स्थाने कथं भवद्भिः किं स्थापितं? वान्यर्थाविव। पुनः तथा न करणीयं। यथा भ्रमरः नूतनानां पुष्पाणां विशेष मकरन्द आस्वादने भ्रमरः लोलुपः यथा भवति भ्रमति, तथैव सुकविरपि काव्ये अतिशयं वैशिष्ट्यं कामयमानः नूतनानां काव्यवचनानां चमत्कारे लुब्धः सन् मनोहरेषु विषयेषु सुंदर शब्देषु सुषमे अर्थसमुदाये च प्रवर्तते इति एवमत्र क्षेमेन्द्रः इत्थम् अत्र कवि शिक्षाभ्यासम् अत्र भवन्तः कुर्यादिति अस्मान् उपदिष्टवान् क्षेमेन्द्रः। एवम् एतावत्पर्यन्तम् अत्र अहमत्र सौन्दर्यलहरी शिवानन्दलहर्योः द्वयोः ग्रन्थयोः विद्यमानान् कांश्चन कविसमयान् अत्र दर्शितवान्। अन्ते तावत् क्षेमेन्द्रेण प्रतिपादितां कविशिक्षां च किञ्चित् अत्र उक्तवान्। एवम् एतावता मदीयं व्याख्यानं समापयामि।
वस्तुतः एतेषां भाषा अत्यन्तं प्रौढा भवति, वयं सर्वे जानीमः। तथा अपि भवतां कृते, छात्राणां भवतां कृते सरलया भाषया यथा भवतां स्पष्टतया अवगमनं भवति तथा उक्तवन्तः। वस्तुतः तत्र क्लेशः अनुभूयते एव। स्वभावतया या भाषा आगच्छति तत्र परिवर्तनं तावत् तथा सुलभं कार्यं नास्ति। भवतां सर्वेषां कृते एतावत् पर्यन्तं शिवानन्दलहर्यां तथा सौन्दर्यलहर्यां च प्रधानानि उदाहरणानि कविसमयस्य विषये स्वीकृत्य एतावत् पर्यन्तम् उद्बोधनं कृतवद्भ्यः डॉक्टर कुम्पल्लि विनयकुमारवर्येभ्यः नितरां मनसा धन्यवादाः समर्प्यन्ते। सम्प्रति विरामकालः, विरामानन्तरम् अन्यत् सत्रं प्रारप्स्यते।